आपद्गतं हसति किं द्रविडान्धमूढ लक्ष्मी स्थिरा न भवति इति किमत्र चित्रम् एतान् प्रपश्यति घटान् जलयन्त्रचक्रे रिक्ता भवन्ति भरिता भरिताश्च रिक्ताः। आपद्गतायामपि स्थित्यां चित्तप्रसादं प्राप्तुं सदा प्रयत्नपराः प्रेक्षकाः। स्थिरां लक्ष्मीं प्रसन्नतया सेवमानाः प्रपन्नं संस्कृतं च युगपत् प्रसारयितुकामाः अयि सहृदयाः दर्शकाः। संस्कृतगतां समृद्धिं यथा प्रसंगं प्रस्तोतुं वार्तावल्याः अभिनवमङ्कमादाय उपस्थिताः वयम्। अहमेष नारायणदत्तः। अहं च एषा लता। नमस्कुर्वः संस्कृतसमृद्धिसमुपासकान् सर्वान् च सुहृद्दर्शकान्। दर्शकाः जानीयुः एव भवन्तः संस्कृतसरस्वती समुपासकाः न तृणाय मन्यन्ते धनधान्यादिकम् अधिकम् इति। उचितमुक्तं भवता, परम् एतदपि सह एव अवधातव्यमस्माभिः यत् धनधान्यादिकं यद्यपि तृणस्वरूपं परं श्रियः खण्डनमपि दुश्शकम् एव। सतृणम् अत्ति इत्येतादृशवचनं मन्ये अत एव सारं बिभर्ति स्वस्मिन्। निस्संशयम्। अथ तृणस्वरूपं कस्यचित् यदि स्वीकृतिः अपि तर्हि मन्ये मतम् एवं विधम् अपि स्थितिसापेक्षम् एव। वस्तुतः मतद्वयस्य पक्षद्वयस्य वा तत्त्वं ज्ञातव्यमेव सर्वैः। तावदधुना जानीमः तृणशब्दसम्बद्धं प्रेरकं हि एतत् सुभाषितम्। तत्त्वज्ञस्य तृणं शास्त्रम् वीरस्य समरस्तृणम् विरक्तस्य तृणं नारी निस्पृहस्य नृपस्तृणम्। तत्वज्ञानी के लिए शास्त्र तिनके के समान होता है, जबकि वीर पुरुष के लिए युद्ध तिनके के समान होता है। ऐसे ही विरक्त व्यक्ति के लिए नारी तिनके के समान होती है और निस्पृह व्यक्ति के लिए राजा तिनके के समान होता है। To a philosopher, scriptures are like straws. To a brave man, so is war. Likewise, to a disinterested soul, a woman is like straw. And to the truly detached, even a king is but straw. निःस्पृहस्य नृपस्तृणम् अहो सुभाषितगतं विशेषकथनम् एतत्। नूनं विशिष्टम् एतत्। दर्शकाः वस्तुतः स्पृहा कारणादेव बहुधा सांसारिकी एषा गतिः। अथ निःस्पृहभावस्य मनसि प्रवेशः यदा स्यात् तदा तु सर्वत्र तृणत्वमेव अनुभूयते। परं संसारस्थः जनः सांसारिकं व्यवहारजातं कदा यावत् न स्प्रष्टुं शक्नुयात्। अत एव संसारगतं वार्तावैविध्यं प्रस्तोतुं सिद्धाः भवामः वयम्। एतदर्थं तु चिरपरिचिते अस्मदीये केन्द्रज प्रभागे उपस्थाप्यन्ते अस्माभिः प्रवाहिवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्यां राइजिंग नॉर्थ ईस्ट इन्वेस्टर्स समिट इत्याख्यस्य शिखरसम्मेलनस्य उद्घाटनं कृतवान्। शिखरसम्मेलनस्य एतस्य उद्देश्यं पूर्वोत्तर दिग्वर्ति भारतस्य अवसराणां भूमिरूपेण प्रकाशनं, वैश्विकस्य गृहगतस्य च निवेशस्य कृते आकर्षणं, प्रमुखहितधारकाणां निवेशकानां नीतिनिर्मातृवर्गस्य च एकस्मिन् मञ्चे समानयनम् इति अस्ति। उपराष्ट्रपतिना जगदीप धनखड़ वर्येण गोवानगर्यां प्रायः 300 कोटि रूप्यकान्वितानां तिसॄणां परियोजनानाम् अभ्यर्पणं राष्ट्राय विहितम्। तत्रत्यं राजभवन परिसरं सम्प्राप्य उपराष्ट्रपतिः आयुर्वेद निष्णातस्य चरकस्य शल्यचिकित्साजनकस्य सुश्रुतस्य च प्रतिमयोः अनावरणं विहितवान्। पाकिस्तान देशस्य मिथ्यात्वम् अथ ऑपरेशन सिन्दूर इत्येतस्य अभियानस्य सफलता विषयं जगत् समक्षम् उपस्थापयितुं देशस्य विभिन्न राजनीतिक दलीय सदस्यानां विभिन्न देशानां यात्राक्रमे शशि थरूर बैजयन्त पाण्डा दले समेत्य समेषामपि निर्धारित दलानां नेतृत्वे प्रतिनिधिमण्डलं विभिन्नेषु देशेषु सम्प्राप्य भारतस्य दृष्टिं प्रकाशयति। देशस्य सीमारक्षणे अद्वितीयं योगदानं कृतवतां सीमासुरक्षाबलस्य वीरसैनिकानां सम्मानार्थं 22तमस्य सीमासुरक्षाबलीयालङ्करण समारोहस्य आयोजने केन्द्रीय गृहमन्त्री अमितशाहः वीरसैनिकान् सम्मानितवान्। अथ उक्तवान् यत् अन्यायस्य विरुद्धं वीरतापूर्वकं युद्धं कृत्वा सीमासुरक्षाबलस्य वीरसैनिकैः सदैव उत्तमम् उदाहरणं प्रस्तुतम्।
भारतेन संयुक्त राष्ट्र सुरक्षा परिषदि पुनरेकवारं पाकिस्तानं भर्त्सितम्। जंग में लोगों की सुरक्षा इति विषये मुक्त चर्चावधौ संयुक्त राष्ट्रे भारतस्य स्थायी प्रतिनिधिः राजदूतः हरीश पी इत्येषः उक्तवान् यत् भारतेन दशकेभ्यः पाकिस्तान प्रायोजितातङ्कवाद्याक्रमणं सम्मुखीकृतम्। अतः पाकिस्तान पार्श्वे जनानां सुरक्षा विषये विचारोपस्थापनपरः अधिकारः नैव अस्ति। नेशनल कैडेट कोर इत्येतेन युव सशस्त्र बलदलेन जगतः सर्वोच्च पर्वतशिखरे माउंट एवरेस्ट इत्यत्र सफलतया आरोहणं कृत्वा तत्र त्रिवर्णध्वजः अपि उत्तोलितः। सामाजिके सञ्जालपटले एक्स इत्यत्र छायाचित्रं प्रकाशयता दलेन क्षणमेतत् ऐतिहासिकं प्रतिपादितम्। सम्यक् प्रियदर्शकाः, प्रवाहि वार्ता प्रस्तुतेः परम् अधुना क्रमः अस्ति वृत्तप्रस्तुतेः। प्रिय प्रेक्षकाः, जानन्त्येव भवन्तः समाजे साम्प्रतं संस्कृतापरपर्यायभूताः राजन्ते केचन जनाः इति। तेषु एव जनेषु विविधपुरस्कारैः विभूषितः प्रसिद्धः जगद्गुरुः रामभद्राचार्यः अचिरादेव विशेषसम्मानेन समलङ्कृतः। आचार्य सत्यव्रत शास्त्रीवर्यात् पश्चात् ज्ञानपीठ पुरस्कारेण पुरस्कृतस्य संस्कृत धुरन्धरस्य जगद्गुरु रामभद्राचार्यस्य उपलब्धिम् एताम् आधृत्य वृत्तमेतत् पश्यामः। कबीर मनीषी परिभू स्वयंभू ज्ञानम पातीत ज्ञानपीठम भारतस्य प्रतिष्ठे द्वे संस्कृतम संस्कृतिस्तथा योस्मान धूर्वती तम धूर वयम वयम धूर्वामः। शताब्दीभ्यः मानव सभ्यतायाः अभिन्नाङ्गत्वेन समाजस्य दर्पणत्वेन संस्कृतेः प्रसारकत्वेन सिद्धं साहित्यं प्राचीनकालतः एव समाजे प्रकृष्टं ज्ञानं प्रसारयत्, जनमनोभिः सहैव सविशेषं रञ्जयति राष्ट्रमपि। भारतीय समाजे समृद्ध साहित्य महत्व दृष्ट्या एव भारतीय साहित्य संस्कृति क्षेत्रे कृतम् अभूतपूर्वं योगदानमुद्दिश्य प्रतिवर्षं प्रदीयते प्रतिष्ठितः साहित्य क्षेत्रगतः सर्वोच्च सम्मानः नाम ज्ञानपीठ पुरस्कारः। तावत् दिल्ली स्थिते विज्ञान भवने संस्कृत साहित्य संस्कृतेः तदा अद्भुतः संगमः नयनगोचरीभूतः यदा 85तमः ज्ञानपीठ पुरस्कारः संस्कृत साहित्य संसारे प्रख्याताय संस्कृत कवये जगद्गुरवे स्वामी रामभद्राचार्याय अथ हिंदी उर्दू साहित्य जगति लोकप्रियाय कवये लेखकाय च गुलजार इत्येतस्मै प्रदत्तं गतः। देवियों और स्वजनों, साहित्य समाज को जोड़ता भी और जगाता भी है। साहित्य की इस शक्ति को सम्मान देते हुए हमारी प्राचीन परंपरा में कवि अर्थात रचनाकार को सबसे अधिक सम्मान दिया गया है और कहा गया है कबीर मनीषी परिभू स्वयंभू अर्थात सृष्टि के रचयिता ब्रह्मा कवि है, मनीषी है, सर्वत्र व्याप्त है और स्वयंभू भी है। भारतस्य प्रतिष्ठे द्वे संस्कृतम संस्कृतिस्तथा भारतस्य द्वे प्रतिष्ठे संस्कृतम संस्कृतिः अतः संस्कृतिस्तारणाय अन्याः भाषा कदापि प्रभविष्यन्त्येव नहीं यथा मदीया संस्कृत भाषा प्रभवति। अवधातव्यमिदं यत् संस्कृत साहित्य क्षेत्रे प्रथमः ज्ञानपीठ पुरस्कारः दिवंगतेन प्रोफेसर सत्यव्रत शास्त्री वर्येण लब्धः आसीत्। एषः द्वितीयावसरः अस्ति यदा संस्कृत साहित्य क्षेत्रे ज्ञानपीठ पुरस्कारः प्रादीयत। वस्तुतः संस्कृत साहित्य क्षेत्रे स्वनामधन्यः पद्मविभूषणं समेत्य विभिन्नैः प्रतिष्ठित सम्मानैः भूषितः भारतीय संस्कृति ध्वजवाहकः आध्यात्मिक गुरुः प्रखर प्रवक्ता संस्कृत परंपरायाः वैश्विक विद्वान् तुलसी पीठाधीश्वरः च जगद्गुरुः स्वामी रामभद्राचार्यः विभिन्नेषु विषयेषु प्रायः 250 ग्रंथान् विरचितवान्। भारत का अर्थ होता है भायामृत, जो निरंतर ज्ञान के अन्वेषण में रत रहता है। और यह ज्ञानपीठ ज्ञानम पातीत ज्ञानपीठम, जो ज्ञान की रक्षा करता है
उसे ज्ञानपीठ कहते हैं। राष्ट्र देवो भव की अवधारणा ही हमारी मूल अवधारणा है। यदि वेद ने 4 को देवता माना तो मैं एक पंचम प्रस्थान उपस्थित करता हूं, राष्ट्र देवो भव। हमारे वेद ने कहा प्रादुर्भूतोस्मि राष्ट्रेस्मिन् कीर्तिमृद्धिं ददाति में। धर्मधुरन्धरः स्वामी रामभद्राचार्यः स्वकृतिमाध्यमेन प्रवचनादिभिः च जनमानसेषु रामभक्तिं प्रसारयति। समाजसेवां च समाचर्य समाजे बहुना समादृतः सन् विशेषतः संस्कृतसंसारे सततं प्रकाशयति ज्ञानप्रकाशमसौ। संस्कृतविषये समाजे जनानाम् आदरः समादरः इतोप्यतिशयः जायमानः अस्ति। इदानीं रामभद्राचार्येण यदा साहित्यं पश्यामः तत् साहित्यं केवलं संस्कृतसाहित्यम् अत्यन्तं दूरगामी साहित्यमिति न चिन्तनीयं। तरुणानां यथा तत्र प्रेरणा स्यात् तादृशं साहित्यं तैः लिखितम्। अयं पुरस्कारः न केवलः कस्मैश्चित् संस्कृत विदुषे प्रदत्तः अपितु पुरस्कारोऽयं समेषां संस्कृतसेविनां कृते संजीवनी बूटी रूपेण स्थास्यति इति अस्माकं हार्दिकी भावना वर्तते। अधिविश्वं भारतीय सांस्कृतिक पौराणिक माहात्म्य प्रचारकाय लब्ध प्रतिष्ठिताय महाकवये रामभद्राचार्य वर्याय प्रदत्तं गतः एषः ज्ञानपीठ पुरस्कारः संस्कृत गौरवम् इतोपि विद्योतयति यद्धि समृद्धं संस्कृत साहित्य जगत् भूयोपि संप्रेरयति संप्रेरयिष्यति च। डॉक्टर लता वसिष्ठः, वार्तावली वृत्तम्, डीडी न्यूज़। साधु ज्ञानपीठ पुरस्कारः तावत् स्वशब्द सामर्थ्यं वहन् संस्कृत वाङ्मय क्षेत्रे कृतभूरिश्रमान् विदुषः अन्यान् अपि प्राप्तः स्यात् इति मे मानसम्। उचितः विचारः एषः, यतः साधारणतः पुरस्कारैः अधिकप्रेरिताः भवन्ति विद्वांसः। विना पुरस्कारादिकमपि परं सन्ति एव स्वनामधन्याः विद्वत्ता मूर्ध्नि च राजमानाः संस्कृताः संस्कृतेतरक्षेत्रीयाः अपि विशिष्टाः जनाः। तेषु एव प्रसिद्धं खगोलवैज्ञानिकं साम्प्रतं परं दिवं प्रयातं डॉक्टर जयंत नार्लीकर वर्यं प्रति श्रद्धावनताः भूत्वा वयं प्रायः 10 वर्षपूर्वाङ्कितं तदा स्मदीय प्राक्तनसहयोगिन्या मङ्गला कवठेकर वर्यया च साधितं साक्षात्कारविशेषम् आदराञ्जलिस्तबकपुरस्सरं पुनः प्रदर्शयामः। वैश्विक विज्ञान पंडितेषु कालिदास इव कनिष्ठिकाधिष्ठितः डॉक्टर जयंत विष्णु नारळीकरः खगोल विज्ञान भौतिक विज्ञान गणित शास्त्र विषयेषु पारंगतः कीर्तिमण्डितो भारतीयः। एतत् क्षेत्रीय प्रगाढानुसन्धानार्थं जागतिकस्तरे वैज्ञानिकानां ललामभूतः डॉक्टर नारळीकरः तृतीय विश्व विज्ञान प्रबोधिनी संस्थायाः भारतीय राष्ट्रीय विज्ञान प्रबोधिनी त्रयस्य च सम्मान्यः अधिसदस्यः। विज्ञान खगोलशास्त्र संबंधी गहनानुसन्धानार्थं भटनागर सम्मान MP बिर्ला सम्मान समलंकृतः असौ वर्तमान शताब्दे 4th वर्षे पद्म विभूषणेति भारतस्य प्रतिष्ठापूर्ण बहुमानेन सभाजितः। प्रधानमंत्री नरेंद्र मोदी की अगुवाई में विकसित भारत के लिए विकसित राज्य 2047 विषय पर आज नई दिल्ली में नीति आयोग गवर्निंग काउंसिल की 10वीं बैठक हुई है। बैठक को लेकर नीति आयोग प्रेस कॉन्फ्रेंस कर रही है। की अध्यक्षता में हुई इस बैठक में राज्यों और केंद्र शासित प्रदेशों के मुख्यमंत्रियों और प्रशासकों ने हिस्सा लिया। इस प्रेस वार्ता के लिए